रामसुग्रीवमैत्री। अग्रजः मृतः इति भावयन् सुग्रीवः दुःखेन नितरां पीडितः सन् सः शक्तिशाली राक्षसः यदि कदाचित् गुहातः बहिः आगच्छेत् तर्हि अपायः निश्चितः इति चिन्तयित्वा महत्या शिलया गुहद्वारं पिधाय आगतवान् आसीत्। किन्तु गुहायां मृतः वाली न खलु। वाली राक्षसं मारयित्वा प्रत्यागच्छन् गुहद्वारां शिलया पिहितं दृष्ट्वा महता क्रोधेन शिलाम् अपसार्य किष्किन्धानगरम् आगतवान्। पुरतः आगत्य स्थितम् अग्रजं विनयेन नमस्कृतवान् सुग्रीवः। किन्तु वाली अनुजस्य भावम् अजानन् तं तीक्ष्णया दृष्ट्या पश्यन् कठोरैः वचनैः निन्दितवान्। सुग्रीवः शिरसि स्थितं किरीटम् अपनीय वालिनः पादयोः पुरतः स्थापयित्वा साष्टाङ्गं नमस्कृतवान्। वालिनः तु शीतला प्रतिक्रिया। नमस्कृत्य उत्थाय उक्तवान् सुग्रीवः, अग्रज, भवान् शत्रुं मारयित्वा प्रत्यागतः इति तु अस्माकं सौभाग्यम्। भवन्तं दृष्ट्वा सर्वे वानराः महान्तं सन्तोषम् अनुभवन्ति। तस्मिन् दिने अहं गुहद्वारसमीपं स्थितवान् आसं खलु। चिरकालानन्तरम् आगतं रक्तप्रवाहं दृष्टवतः मम विवेकः शोकवशात् विपर्यस्तः जातः। राक्षसः पुनरपि अस्मान् यथा न पीडयेत् तथा करणीयम् इति उद्देश्येन अहं गुहद्वारं शिलया पिधाय प्रत्यागतवान्। अहं तु सिंहासनारोहणं सर्वथा न इच्छामि। राज्यं क्षणकालम् अपि राजरहितं न भवेत् इति वदन्तः मन्त्रिप्रभृत्ययः मम पट्टाभिषेकं कृतवन्तः। किन्तु इदानीं भवान् एव उपस्थितः अस्ति। भवान् एव अस्माकं राजा। अहं तु यथा पूर्वं युवराजः भविष्यामि। माम् अन्यथा मा भावयतु कृपया इति। वाली तु कोपान्धः सन् अनुजस्य सुग्रीवस्य प्रार्थनां तृणीकृत्य अवाच्यैः शब्दैः तं बहुधा निन्दितवान्। वालिनम् उद्दिश्य किमपि वक्तुं कस्यापि धैर्यं न आसीत्। सुग्रीवः तु अवमानभारेण शिरः अवनमय्य तूष्णीं स्थितवान्। अहं एषः सुग्रीवः च मायाविराक्षसम् अनुसृत्य गतवन्तौ। मायावी अन्धकारमयीं गुहां प्रविष्टवान्। शत्रोः मारणं विना प्रतिगमनम् अनुचितम् इति निश्चित्य अहम् एतं सुग्रीवं गुहद्वारसमीपे स्थातुम् आदिश्य गुहां प्रविष्टवान्। गुहायां मायावी सुलभतया न लब्धः। तं सर्वत्र अन्विष्य विरोधम् आचरतः तदनुयायिनः मारयित्वा मायाविनम् अपि यमसदनं सम्प्रेष्य अहं प्रतिनिवृत्तः। किन्तु गुहातः बहिः आगन्तुं मया मार्गः एव न प्राप्तः। द्वारसमीपे स्थित्वा अहम् एतं सुग्रीवं बहुधा आहूतवान्। अन्ते मया ज्ञातं यत् एषः दुष्टः शिलया गुहाद्वारं पिधाय गतः इति। अहं तां शिलां पादाघातेन भित्त्वा बहिः आगतवान्। भ्रातृद्रोहिणम् एतं मम राज्यात् निष्कासयिष्यामि। अस्मत्कुलोत्पन्नः इति मारणात् मोचितः अस्ति एषः इति तत्र सम्मिलितान् उक्त्वा सुग्रीवं ततः प्रेषितवान्। सुग्रीवस्य पत्नीं रुमां स्वस्य पत्नीं कृतवान्। वालितः भीतः सुग्रीवः वालिप्रवेशानर्हे ऋष्यमूकपर्वते वसितं कृतवान्। हनुमान्, जाम्बवान्, मैन्दः, द्विविदः इति एते चत्वारः सुग्रीवस्य मन्त्रिणः आसन्। राज्यात् निष्कासितः सुग्रीवः कथमपि दिनानि यापयन् आसीत्। ऋष्यमूकपर्वते स्थितः सुग्रीवः कदाचित् परितः पश्यन् आसीत्। तदा तेन पम्पासरोवरतीरे अरण्यप्रदेशे सञ्चरन्तौ द्वौ तेजस्विनौ दृष्टौ। तयोः दर्शनात् सुग्रीवः नितरां भीतः। तौ तु दृढकायौ धनुर्धारिणौ च।
एतौ प्रायः वालिपक्षीयौ स्याताम्। मतङ्गमुनेः शापस्य कारणतः वाली अत्र ऋष्यमूकपर्वतम् आगन्तुं न शक्नोति। मां मारयितुम् इच्छन् सः एतौ पुरुषौ प्रेषितवान् स्यात्। अन्यथा घोरे अरण्ये मानवानाम् उपस्थितिः सर्वथा असाध्या एव इति आलोचितवान् सुग्रीवः। अग्रे किं करणीयम् इति अजानन् पञ्जरस्थः सिंहः इव इतस्ततः भ्रमति। सुग्रीवस्य चिन्ताक्रान्तं मुखं दृष्ट्वा तस्य मन्त्रिणः अपि खिन्नाः। हनूमान् अग्रे आगत्य पृष्टवान्, प्रभो, कस्मात् अपि कारणात् भवान् भीतः इव भाति। वालिनः भयं तु अत्र नास्ति, एवं तर्हि भीतिः कुतः इति। तत्र पम्पासरोवरतीरे स्थितम् अरण्यप्रदेशं पश्यतु। तेन भवान् एव स्वयं भीतेः कारणं जानाति। तत्र दृढकायौ धनुर्धारिणौ तरुणौ सञ्चरन्तौ दृश्येते। मम संहारणार्थं वाली तौ प्रेषितवान् स्यात् इति तर्कयामि अहम्। राजनीतिः कदा कथं भवति इति कोऽपि ज्ञातुं न शक्नोति खलु। राजानः शत्रोः नाशार्थं बहुधा उपायम् अन्विष्यन्ति। वाली तु तीक्ष्णमतिः, अतः तेन एतत् कृतं न स्यात् इति वक्तुं न शक्यते। वस्तुस्थितिः का इति ज्ञातव्यम् अस्माभिः। भवान् रहस्यरूपेण पम्पातीरं गत्वा तयोः परीक्षां करोतु। तयोः सम्भाषणं शृणोतु। तयोः व्यवहारं परिशीलयतु। तौ आयुधानि धृत्वा अरण्ये किमर्थं सञ्चरन्तः इत्यपि जानातु। यदि मम विषये तयोः द्वेषभावः स्यात् तर्हि उपायेन तं भावं परिवर्तयितुं प्रयत्नं करोतु। प्रथमं तत्र गत्वा परिस्थितिं परिशील्य यथोचितं निर्णयतु इति सूचितवान् सुग्रीवः। हनुमान् एतत् अङ्गीकृत्य रामलक्ष्मणयोः समीपं गतवान्। एवं गमनसमये सः वानररूपं परित्यज्य ब्रह्मचारिवेषं प्राप्तवान् आसीत्। सः तयोः समीपं गत्वा उक्तवान्, आर्यौ, भवन्तौ राजर्षि इव देवतारूपिणौ इव व्रतधारिणौ इव दृश्येते, किन्तु भवतोः विशालौ भुजौ बलसूचकौ हस्तौ इत्यादीन् दृष्ट्वा तर्कयामि यत् भवन्तौ राजकुलोत्पन्नौ स्याताम् इति। कौ भवन्तौ? केन कारणेन अत्र आगतवन्तौ इति। रामः लक्ष्मणः च किमपि उत्तरम् अयच्छन्तौ मौनं स्थितवन्तौ। तदा हनुमान् पुनः उक्तवान्, सुग्रीवो नाम धर्मात्मा वानरराजः कश्चित् अस्ति। बलशाली तस्य अग्रजः क्षुल्लकेन कारणेन तं राज्यात् निष्कासितवान्। सुग्रीवः इदानीं कष्टम् अनुभवन् जीवति। हनूमान् नाम वानरः अहं तस्य सुग्रीवस्य मन्त्री अस्मि। वस्तुस्थितिं ज्ञात्वा आगच्छतु इति आदिश्य सुग्रीवः मां प्रेषितवान् अस्ति। कामरूपी अहम् अपेक्षितं रूपम् इच्छामात्रेण प्राप्नोमि। यद्यपि अहं ब्रह्मचारिवेषेण आगतः, तथापि वस्तुस्थितिं दर्शनमात्रेण निवेदयन् अस्मि। यतः दर्शनमात्रेण भवतोः मम विश्वासः उत्पन्नः। तत्र दृश्यते खलु ऋष्यमूकपर्वतः, तस्मिन् सुग्रीवः निवसति। गुणग्राही सः भवतोः मैत्रीम् अभिलषति इति। एतत् वचनं श्रुतवतः रामस्य मुखं विकसितम् अभवत्। पूर्वं कबन्धः नाम राक्षसः उक्तवान् आसीत् यत् रावणेन नीतां सीतां प्रत्यानेतुं वानरराजस्य सुग्रीवस्य मैत्री प्राप्तव्या इति। तादृशः क्षणः इदानीम् उपस्थितः अस्ति इति भावयन् रामः लक्ष्मणम् उक्तवान्, सहोदर, निध्यञ्जनौषधीमूलं खनता साधितो निधिः इतिवत् अस्माभिः द्रष्टुम् इष्टः सुग्रीवः स्वयम् अस्मत्समीपं मन्त्रिणं प्रेषितवान् अस्ति। एषः मन्त्री हनूमान् कार्यज्ञः सूक्ष्मग्राही च।
कथनशैली एव एतस्य निष्कपटतां निर्मलचित्ततां च प्रदर्शयति। अतः एतेन सह निश्शङ्कं वार्तालापः कर्तुं शक्यते इति। तदा लक्ष्मणः हनूमन्तम् उक्तवान्, आवां रामलक्ष्मणौ नाम सहोदरौ। सुग्रीवस्य गुणातिशयाः अस्माभिः श्रुताः। तम् अन्विष्यन्तौ एव आवाम् अत्र आगतवन्तौ। सुग्रीवस्य मैत्रीं प्राप्तुम् आवां सिद्धौ एव इति। लक्ष्मणस्य वचनं श्रुत्वा हनूमान्, ययोः मैत्री सुग्रीवेण इष्टा तौ अपि सुग्रीवस्य मैत्रीम् इच्छतः सर्वं दैवयोगात् सम्पन्नम् इति भाति। एतयोः कष्टं किमपि स्यात्, अतः एतौ प्रायः सुग्रीवस्य मैत्रीम् इच्छतः। एतयोः मैत्रीं प्राप्य सुग्रीवः स्वराज्यं प्रतिप्राप्तुम् अर्हति इति आलोच्य तौ पुनः पृष्टवान्, याभ्यां भवद्भ्यां राज्यं शासनीयम् आसीत् तौ भवन्तौ किमर्थम् एतद् घोरम् अरण्यम् आगतवन्तौ इति। तदा रामस्य नेत्रसङ्केतानुसारं लक्ष्मणः उक्तवान्, आवाम् अयोध्याधिपस्य दशरथस्य पुत्रौ। वस्तुतः तु एतेन रामेण सिंहासनम् अलङ्करणीयम् आसीत्, किन्तु एषः पितृवचनपरिपालनार्थम् अरण्यम् आगतः। अहम् अग्रजम् अनुसृतवान्। एतस्य पत्नी सीता अपि पतिम् अनुसृतवती। कश्चन मायावी राक्षसः आवयोः अनुपस्थितौ एतस्य पत्नीं सीताम् अपहृत्य नीतवान्। कबन्धः नाम राक्षसः सूचितवान् यत् सुग्रीवद्वारा सीतापहारकस्य राक्षसस्य वार्ता ज्ञायते इति। आश्रितरक्षकः एषः इदानीं सीतान्वेषणविषये सुग्रीवस्य साहाय्यम् इच्छति। सुग्रीवः यदि आवयोः मैत्रीम् अङ्गीकुर्यात् तर्हि आवां कृतज्ञौ स्याव इति। तदा हनुमान् उक्तवान्, अस्माकं राजा सुग्रीवः अपि भवादृशानां साहाय्यम् इच्छति, यतः तदीयं राज्यं पत्नी च अग्रजेन वालिना वशीकृतम् अस्ति। अतः रामस्य सुग्रीवस्य च समानं दुःखम्। समानशीलव्यसनेषु सख्यं युज्यते। अतः आगच्छतां सुग्रीवसमीपं गच्छाम इति। अनन्तरं हनूमान् ब्रह्मचारिवेषं परित्यज्य निजरूपं धृत्वा रामलक्ष्मणौ भुजयोः उपरि आरोप्य ऋष्यमूकपर्वतं गतवान्। ऋष्यमूकपर्वते सुग्रीवः न दृश्यते स्म। भीतः सः मलयपर्वतं गत्वा निलीय स्थितवान् आसीत्। हनूमान् रामलक्ष्मणौ ऋष्यमूकपर्वते अवतार्य मलयपर्वतम् आगत्य सुग्रीवं दृष्ट्वा उक्तवान्, तत्र स्थितौ रामलक्ष्मणनामकौ दशरथपुत्रौ पितृवाक्यपरिपालनार्थं रामः अरण्यम् आगतः। अग्रजम् अनुसृत्य लक्ष्मणः, पतिम् अनुसृत्य पत्नी सीता च आगतौ। सा सीता केनापि राक्षसेन अपहृता इति श्रूयते। अतः तौ भवतः मैत्रीम् इच्छतः। तयोः मैत्र्या अस्माकम् अपि लाभः स्यात् इति अहं भावयामि। अतः तयोः मैत्रीम् अङ्गीकृत्य तौ सत्करोतु इति। एतत् श्रुत्वा सन्तुष्टः सुग्रीवः रामलक्ष्मणयोः समीपम् आगत्य विनयेन नमस्कृत्य रामम् उक्तवान्, हनूमतः मुखात् भवतोः विषये मया सर्वं ज्ञातम्। राजपुत्रः भवान् वानरकुलोत्पन्नस्य मम मैत्रीम् इच्छति यत् तत् मम सौभाग्यम्। एषः मम हस्तः स्नेहार्थं प्रसारितः अस्ति। भवतः हस्तं मम हस्तस्य उपरि स्थापयतु। स्नेहधर्मं पालयिष्यावः आवाम् इति। अनन्तरं स्वस्य हस्तम् अग्रे प्रसारितवान्। रामः सुग्रीवस्य हस्तं प्रीत्या गृहीत्वा तं दृढम् आलिङ्गितवान्। हनूमान् अरणिमथनं कृत्वा अग्निम् उत्पाद्य तयोः पुरतः स्थापितवान्। तौ अग्निं प्रदक्षिणीकृत्य अग्निसाक्षितया मैत्रीम् अङ्गीकृतवन्तौ। सुग्रीव
अद्य आरभ्य आवाम् आत्मीयौ स्नेहितौ। इतः परं परस्परयोः दुःखे सुखे च परस्परयोः सहभागः भविष्यति इति उक्तवान् रामः। अनन्तरं सुग्रीवः वृक्षशाखां छित्त्वा भूमौ प्रसार्य रामम् उपवेश्य स्वयम् अपि उपविष्टवान्। हनूमान् चन्दनवृक्षशाखाः आनीय भूमौ प्रसार्य लक्ष्मणम् उपवेशितवान्। अनन्तरं सुग्रीवः वालिविरोधः कथं जातः इति विस्तरेण निवेद्य रामम् उक्तवान्। राम, वालितः अहं नितरां भीतः अस्मि। एतस्माद् भयात् मां रक्षितुं भवान् एव समर्थः, नान्यः इति। सुग्रीवस्य वचनं श्रुत्वा रामः मन्दहासपूर्वकम् उक्तवान्। मित्र, उपकारः कृतः चेदेव मैत्र्याः साफल्यम्। भवतः पत्नीं राज्यं च स्वायत्तीकृतवन्तं वालिनम् अहं मारयिष्यामि। अतः इतः परं वालिविषयिणी भीतिः किञ्चिदपि मास्तु भवतः इति। एतत् श्रुत्वा नितरां सन्तुष्टः सुग्रीवः, राम, हस्तच्युतं राज्यं पत्नीं च भवतः अनुग्रहात् अहं यदि प्रतिप्राप्तुं शक्नुयाम् तर्हि आत्मानं धन्यं भावयेयम्। प्रत्युपकाररूपेण अहं सीताम् अन्विष्य आनेष्यामि। सा स्वर्गे पाताले अन्यत्र यत्र कुत्रापि वा भवतु, ताम् अन्विष्य आनेष्यामि एव। हा स्मृतम्, केभ्यश्चित् दिनेभ्यः पूर्वं केनचित् राक्षसेन आकाशमार्गेण नीयमाना काचित् चतुर्भिः मन्त्रिभिः सह उपविश्य वार्तालापं कुर्वतः मम पुरतः स्वस्य आभरणानां ग्रन्थिं पातयित्वा गतवती आसीत्। अहं भावयामि सा एव सीता स्यात् इति। तया पातितानि आभरणानि मया सुरक्षितं स्थापितानि। तानि भवान् अभिज्ञातुं शक्नुयात् इति उक्तवान्। तदा रामः उत्कण्ठया उक्तवान्, मित्र, तानि आभरणानि कुत्र? शीघ्रं तानि अत्र आनयतु इति। सुग्रीवः झटिति उत्थाय गत्वा गुहायां रक्षितम् आभरणग्रन्थिम् आनीय ग्रन्थिं शिथिलीकृत्य रामस्य पुरतः तानि आभरणानि प्रसारितवान्। राम, पश्यतु तावत् इति उक्तवान्। वस्त्रग्रन्थेः दर्शनमात्रेण एव रामः तत् अभिज्ञातवान् आसीत्। आभरणानां दर्शनेन तु निश्चितम् अभवत् यत् एतानि सीतायाः इति। तानि दृष्ट्वा हा सीते इति वदन् अश्रूणि स्रावयन् रामः मूर्छां गतः। लक्ष्मणस्य नेत्राभ्याम् अपि अश्रूणि आगतानि। किञ्चित् कालानन्तरं सचेतनतां प्राप्य रामः लक्ष्मणम् उक्तवान्, लक्ष्मण, राक्षसेन नीयमाना सीता स्वस्य अभिज्ञानार्थम् एतानि आभरणानि पातितवती। एतानि पूर्वं यथा आसन् तथैव सन्ति इदानीम् अपि इति। तदा लक्ष्मणः गद्गदस्वरेण उक्तवान्, अग्रज, अहम् एतत् केयूरं, कर्णकुण्डलम्, अन्यानि आभरणानि वा अभिज्ञातुं न शक्नोमि, किन्तु नूपुरद्वयं तु निश्चयेन अभिजानामि। यतः पादवन्दरसमये तद्द्वयं सदा पश्यामि स्म अहम्। एतद्द्वयं तु पूर्वं यथा तथैव अस्ति इदानीम् अपि इति। रामः सुग्रीवं दैन्येन पश्यन् पृष्टवान्, सुग्रीव, राक्षसेन सा कस्यां दिशि नीयमाना आसीत् इति। अनुवर्तते।